श्री गुरु ओम असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मामृतम्। ओम शांति। प्रश्न हम्म का एक अंतर्गत है मृतादिगण। हम्म इसमें 5 धातुएं पड़ रखी है। हम्म 5 धातुएं पड़ रखी है उदाहरण की, फिर धातुएं पड़ रखी है लेकिन उसका तो experiment का कोई स्वाद नहीं होता है। हम्म उस गण के अंदर जब भी हमने कोई कार्य करना होता है तो उस धातु के ऊपर कार्य का कोई असर नहीं होता है। दो ही वो धातु कदस्ति न यथा द्युतादि द्युत व्योलुंगी पुनः वृद्ध्यासनो इति एकं सूत्रमस्ति। हाँ तदेव कथयामि। वृद्ध्यासनो पुनः अस्ति लुटि च लुटि च कल्प तत्रापि काशी च कल्प इति पृथक् स कार्यम् उच्यते। इति यद्यपि वृत्तादिगणं गणे पञ्चधातवः सन्ति परन्तु कृप् धातोः तत्र विशिष्य कार्येषु विधानमस्ति इति कृत्वा तत्र चत्वारः एव उच्यन्ते। वृत्तादिगणे पञ्चधातवः सन्ति परं पुनरपि तत्र कृप् धातोः पृथक् कार्यं विधीयते। पृथक् सः लुटि च कल्प काशी च कल्प तत्रापि सप्तमे अध्याये भी एकं सूत्रमस्ति। द्वितीय पादे। हाँ जी। बोल। अच्छा तर्हि तद् सप्तमे अध्याये न वृद्भ्यश्चतुर्भ्यः इति सूत्रानन्तरं तदस्ति अग्रिमं सूत्रं काशी च क्लिपः। तदेव तदेव कारणमस्ति। कथं सूत्रमस्ति। मन 3 व्याख्यान शयनासन स्थान याजकादि क्रियता है। मनंतम तिनंतम व्याख्यान शयन आसन स्थान याजकादि इत्येतानि याजकादया क्रीत शब्दस्य उत्तरपदम् अन्तोदात्तं भवति। क्रीत शब्दस्य उत्तरपदम् अन्तोदात्तं भवति। मन रथ वर्त्म शकट वर्त्म अन्तोदात्तं 3 पाणिनि कृति।
याजकादय क्रीत शब्दस्य उत्तरपदमन्तोदात्तं भवति। मनन्तं तिङन्तं व्याख्यान शयन आसन स्थान इत्येतानि याजकादयस्य याजकादि क्रीत शब्दस्य उत्तरपदमन्तोदात्तं भवति। मन रथ वर्त्म शकट वर्त्म तिन पाणिनि कृति आपिशली कृति व्याख्यान ऋगयन व्याख्यान छंदो व्याख्यान शयन राज शयनम ब्राह्मण शयनम आसन राजासनम ब्राह्मणासनम स्थान गोस्थानम अस्थानम याजकादि ब्राह्मण याजका क्षत्रिय याजका ब्राह्मण पूजका क्षत्रिय पूजका याजकादयो ये याजकादि भी याजकादि विस्सेति षष्ठी समासार्था पठ्यन्ते तैव गृह्यन्ते क्रीत गोक्रीता सुकृता एते शब्दा मनन रथवर्त वृत्ते वृतु धातो अधिकरणे मनिन् कर्तृषष्ठ्या समासा वर्तते अस्मिन् इति वर्त्म रथवर्त्म तीन पाणिनि कृति आपिशली कृति ऋगयन व्याख्यान छंदो व्याख्यान ऋगयन इति भवति ऋक् संहिता ऋगयन व्याख्यान अन्तोदात्तम् अस्ति सर्वत्र राजशयनं ब्राह्मण शयनं राजासनं ब्राह्मणासनं स्थान गोस्थानम अश्वस्थानम याजकादि ब्राह्मण याजका क्षत्रिय याजका ब्राह्मण पूजका क्षत्रिय पूजका याजकादयो ये याजकादि विश्चैति षष्ठी समासार्था पठ्यन्ते तैव हि गृह्यन्ते क्रीत गवाक्रीता गोक्रीता अश्वक्रीता कृत स्वरापादोयम योगा गो गदिकारको पदात् कृत इति उत्तर पद प्रकृति स्वरा प्राप्नोति तदपवादा अन्तोदात्तः विधीयते क्रीत शब्दे तु तृतीया कर्मणि इति अस्य अपवादः क्रीत शब्दे तृतीयान्तं पूर्वपदं प्रकृति स्वरं भवति तस्य अपवादः अस्ति व्याख्यान शयन आसन स्थान स्थानानाम अभाव कर्मार्थम ग्रहणम भाव कर्म णो भिन्ने अर्थेपि व्याख्यान शयन आसन स्थान एते भाव अनोभाव कर्म वचन इति सूत्रात् यत्र प्राप्त इति सूत्रेण यत्र न प्राप्नोति तत्रापि उदात्तत्वं स्यात् यतोहि व्याख्यान इति करणकारके शयनम इति किमस्ति कस्मिन् कारके अस्ति शयनम अधिकरण कारके अनोभाव कर्मवचन भाववाची भाव भाववचनम कर्मवचनम च अनप्रत्यान्तम उत्तरपदम कारकात् परमन्तोदात्तं भवति अत्र तु व्याख्यान शयन व्याख्यान इति करणकारके अस्ति शयनम इति अधिकरणकारके अस्ति अथ व्याख्यान शयन आसन इति अधिकरणकारके पुनः गो स्थानम इति अधिकरणकारके अनोभाव कर्मवचन इति न प्राप्नोति कारकादिते प्रकृति प्रहृति अत्र गतिरनन्तरा इति सूत्रं जातम् अनंतर गतेः प्रकृतिस्वरा तादौ च नीति कृत्यतौ अस्तु पूर्वक प्रकृतिस्वरा तिन प्रत्ययो अस्ति तकारादौ अतौ तकारादौ भिन्ने नहीं तादौ च नीति तकारादौ नीति प्रत्यय अतौ
प्रकार भिन्ने एतत् अवरोधे पाठम्। सप्तम्यः पुण्यम् सप्तम्यन्तात् परं पुण्यम् इत्येतद् उत्तरपदम् अन्तोदात्तं भवति। अध्ययने पुण्यम् अध्ययन पुण्यम वेदे पुण्यम वेद पुण्यम सप्तमी योग विभागात् समासः तत्पुरुषे तुल्यार्थिति पूर्वपद प्रकृति स्वरत्वं प्राप्तम् इति अन्तोदात्तत्वं विधीयते। पूर्वपद प्रकृति स्वरत्वम् तत्पुरुषे तुल्यार्थितिया सप्तमी उपमान सप्तमी अस्ति तत्र। उणादीनां तु व्युत्पत्ति पक्षे कृत स्वरेण आदात्तं पुण्य शब्दः स्यात्। यदि उणादि व्युत्पन्नाः सन्ति तदा किं स्यात् कृत स्वरेण आद्युदात्तः पुण्य शब्दः स्यात्। कदि कारकोपदात् कृत पक्षद्वयम् अस्ति उणादीनां विषये। व्युत्पत्ति पक्ष अव्युत्पत्ति पक्ष। व्युत्पत्ति पक्ष कथं ज्ञायते? अतः क्री कमी कंस कुंभ पात्र कुशा तत्र कम धातुरपि निर्दिष्ट कंस शब्दो भी निर्दिष्ट। क्रीम अतः क्री कमी कंस कुंभ पात्र कमी ग्रहण ग्रहणेनेव कंस ग्रहणस्यापि सिद्धे कंस ग्रहणम उणादिषु पाक्षिक व्युत्पत्ति कार्य। कम धातो कंस शब्दों भी सिद्ध्यति तदा अतः क्रीकमी कंस कमी ग्रहणेनेव सिद्धे कंस किमस्ति पूर्वपद अतः क्रीकमी कंस इत्यत्र कमी ग्रहणेनेव सिद्धे कंस ग्रहणात् उणादिषु पाक्षिक व्युत्पत्ति कार्यमस्ति। सप्तम्या इति किं वेदेन पुण्यम वेद पुण्यम तृतीया पूर्वपदमस्ति। अतः अत्र पूर्वपद प्रकृति स्वरः वेदेन पुण्यम उनार्थ कलम तृतीयाया उनार्थानि उत्तरपदानि कलह शब्दस्य तृतीयान्तात् पराणि अन्तोदात्तानि भवन्ति। माशोनम कार्षापणोनम माश विकलम कार्षापण विकलम मासोनम कार्षापणोनम माश विकलम कार्षापण विकलम मासोनम इति अन्तोदात्त अस्ति ऊन शब्द कार्षापणोनम माश विकलम कार्षापण विकलम कलह शब्दासी कलह वाक कलह धान्य से साध्य प्रयोग ऊनार्थ तृतीया पूर्वपद प्रकृति स्वरापवादो अत्र केचित् अर्थे इति स्वरूप ग्रहणम् इच्छन्ति। ऊनार्थ इति ऊन शब्दे अर्थ शब्दे कलहवाचिनी ऊन इत्यनेन ऊनार्थ अर्थ ग्रहणं व्याख्यानात् भविष्यति। पुनः अर्थ शब्दः स्वरूप ग्रहणवाची अर्थ ग्रहण अर्थ शब्दः स्वरूप परा ऊन शब्देन कथम अर्थ ऊनार्थानां ग्रहणं कथम भविष्यति व्याख्यानेन स्वरूप ग्रहणं न
ग्रहीष्यते ऊन शब्देन एव तु अर्थ निर्देशार्थेन तदर्थानां ग्रहणमिति प्रतिपदोक्तत्वादेव तृतीय समास परिग्रहे सिद्धे तृतीय ग्रहणं स्पष्टार्थ। यदि अर्थ ग्रहणस्य स्वरूप ग्रहणमस्ति अर्थ ग्रहणेन अर्थ शब्दा गृह्यते तर्हि ऊन शब्दस्य ये अर्थवाचिनः शब्दे सन्ति मा शब्दः कार किमस्ति विकल शब्दः इत्येवमादयः ये शब्दाः सन्ति तेषां ग्रहणं कथं भविष्यति इति प्रश्नः। यदि अर्थ शब्दः स्वरूपपरः अस्ति तर्हि ऊनार्थाय गृह्यन्ते ऊन अर्थवाचिनः शब्दाः विकलादयः तेषां ग्रहणं कथं भविष्यति तर्हि अस्य उत्तरम् अस्यां पंक्तौ दीयते ऊन शब्देन तु अर्थ शब्द निर्देशार्थेन ऊन शब्दमेव व्याख्यास्यामः कि अर्थवाचिनामपि ग्रहणम् अत्र भवति। समरूपं शब्दस्य शब्दसंज्ञा यद्यपि भवति परं क्वचित् अर्थवाचिनोऽपि क्रियन्ते यथा तत्र क्वचित् क्वचित् तु अर्थवाचिनोऽपि गृह्यन्ते तर्हि व्याख्यानात् तथा वयम् अर्थ व्याख्यानं करिष्यामः। यानी अर्थ निर्देशार्थत्वं व्याख्यास्यामः। ऊन शब्दः ऊनार्थवाचिनो ग्राहको अस्ति। पुनः अत्र प्रयोग अस्ति धान्य से साध्य प्रयोजन अर्थ मानी अभिलषित पदार्थ या अभिलाषा भवतो विद्यार्थो अस्ति केवला न तु अन्यार्थः। यथा मया अयं प्रयोगः भवतः विद्यार्थो अस्ति केवला न तु अन्यार्थः। आपका विद्या से प्रयोजन है कोई और अन्य से प्रयोजन नहीं है। भवतो विद्यार्थो अस्ति केवला न तु अन्यार्थः। मम धान्यार्थो अस्ति धान्य की गर्ज बोलते हैं ना। मम धान्यार्थ है मेरी धान्य की गर्ज है। मुझे इससे क्या मतलब मुझे तो धान्य से मतलब ऐसे बोलते हैं ना। मम धान्यार्थो अस्ति तर्हि अर्थ शब्द यदा अर्थ शब्द परा ग्रहीष्यते तदा धान्येन अर्थ धान्यार्थ माने धान्य से प्रयोजन धान्य से साध्य प्रयोजन अर्थ अभिलषित पदार्थ धान्य की गर्ज धान्य की जरूरत धान्यार्थ। मिश्रम च अनुसर्गम असंधौ तृतीयाया इति वर्तते। उपरिष्टात् मिश्र इत्येतद् उत्तरपदम् अनुपसर्गम तृतीयांतात् परम अंतोदात्तं भवति असंधौ गम्यमाने। असंधौ अत्र संधि किं भवति तो ज्ञापयन्ति अत्र गुड़ मिश्रा तिल मिश्रा सर्पी मिश्रा गुड़ से मिली हुई कुछ चीज तिल से मिली हुई सर्पी मिश्रा मिश्रमिति किं गुड़ धानात्र मिश्रणं न भवितुमर्हति न। गुड़ पृथक तिष्ठति धाना पृथक तिष्ठन्ति परम यथा मिश्र उत्तरपदे अस्ति अस्तु गुड़ धानात्र धान उत्तरपदे अस्ति न तो मिश्र उत्तरपदे। मिश्र यदा उत्तरपदं भवति उपसर्ग रहितं भवति तो तृतीयांतात् परमन्तोदात्तं भवति असंधौ गम्यमाने। संधि न स्यात् मेलनं न स्यात्। गुड़ मिश्रा तिल मिश्रा सर्पी मिश्रा अत्र मिश्र शब्द उपसर्ग रहितोपि अस्ति। यथा यदि गुड़ तेन मिश्र लक्षण इति सोपसर्गेण अपि मिश्र शब्देन तृतीया समासो भवति। गुड़ सम्मिश्रा एकम् उदाहरणमस्ति।
तर्हि अत्र समासः केन अस्ति? इ अनुपसर्गग्रहणं ज्ञापकं यत् अन्यत्र मिश्रग्रहणे सोपसर्गग्रहणम् अपि भवति। अन्यत्र अष्टाध्याय्यां मिश्र शब्दस्य क्वचित् ग्रहणम् अस्ति तथा सोपसर्गस्यापि। यतोहि मिश्र शब्दे कार्यमुच्यमानम् उपसर्गसहिते कथं भविष्यति? तर्हि अनेन एव अनुपसर्गग्रहणेन तद् ज्ञाप्यते यत् अन्यत्र मिश्रग्रहणे सोपसर्गस्यापि ग्रहणं भवति। तेन मिश्रलक्षणैः सोपसर्गेणापि मिश्रशब्देन तृतीयः समासः भवति। प्रथम द्वितीय अध्याये प्रथमे पादे 63तमं सूत्रमस्ति। किं सूत्रमस्ति? पूर्वसदृशसमानार्थ कल निपुण मिश्रलक्षणैः। पूर्वसदृशसमानार्थ ब्राह्मणैः सह सम्मिश्राः। मिश्र शब्देन तृतीय समासोऽपि भवेत् भविष्यति। असन्धो इति किं? ब्राह्मण मिश्रो राजा। अत्र संधि अस्ति न, मिश्र शब्द संधि अर्थो अस्ति। संधि विग्रह यान तत्र षड् राज्यां षट् किं भवन्ति? विग्रह यान आसन संधि राजानः एवं कुर्वन्ति, संधिं कुर्वन्ति, युद्धं कुर्वन्ति, दानं ददाति, एवं एवं अन्येन सह किमपि कुर्वन्ति। तर्हि ब्राह्मण मिश्रो राजा, ब्राह्मणै मिश्रः संगतो राजा, ब्राह्मणों से मिला हुआ राजा। ब्राह्मणी से संहिता एकार्थम आपन्न, ब्राह्मणी से ऐकार्थ्यम आपन्न राजा अस्ति। एक भिन्न अर्थो यस्य एकार्थ तद्भव एकार्थम तदापन्न प्राप्त। संधि शब्दस्य पणबन्धेन एकार्थम उच्यते। केचित् पुनराहु गृह्यमाण विशेषा प्रत्यासत्ति संधि। अत्र राज्यों ब्राह्मणी से देश प्रत्यासत्तो भी सत्यां मूर्ति विभाग स्वरूप भेदो गृह्यते इति ब्राह्मण मिश्रो राजा इति प्रत्युदार्यते। राज्यों ब्राह्मणानां च मूर्ति विभागः। राज्य राजाना पृथक् सन्ति, ब्राह्मणा पृथक् सन्ति, मिश्रणं न भवति। एवं यथा गुडधानानां मिश्रणं भवति, एकत्र स्थापनं जायते, तथात्र न भवति। मूर्ति विभाग स्वरूप भेदो गृह्यते। मूर्ति विभाग स्वरूप भेदो गृह्यते। ये ब्राह्मण मिश्रो राजा इति प्रत्युदार्यते। गृह्यमाण विशेषा प्रत्यासत्ति संधि। अत्र संधि इति पणबन्धेन एकार्थमुच्यते। एको अर्थः संधि शब्दस्य पणबन्धेन एकार्थता। पणबन्धेन किं भवति? भवान् अस्मदर्थं यदि मे भवान् इदं कुर्यात् ततो अहमपि भवते इदं करिष्यामि। एवं जातिकं परिभाषणं पणबन्धः उच्यते। यदि आप मेरे लिए ऐसा करते हैं तो मैं भी आपके लिए ऐसा करूंगा। एवं रीत्या यदा कश्चित् पणबन्धः अनुबन्ध कश्चित् पणबन्धः क्रियते। यदि मे भवान् इदं कुर्यात्, यदि आप मेरे लिए ऐसा करेंगे, अहमपि ते इदं करिष्यामि, अहमपि भवते इदं करिष्यामि। तर्हि तेन पणबन्धेन यद् ऐकार्थ्यम् अस्ति तत् संधि उच्यते। तो प्रत्युदाहरणे संधौ सति संधि अर्थे ब्राह्मणैः सह संहिता एकार्थम आपन्न राजा अस्ति। अपरे पुनराहु गृह्यमाण विशेषा प्रत्यासत्ति संधि। गृह्यमाणो विशेषो यस्यां प्रत्यासत्तो। प्रत्यासत्ति इति सामीप्ये संबंध। गृह्यमाणे विशेषो यस्यां प्रत्यासा गृह्यमाण विशेषा संधि इति केचिदेवम् आहुः तत्रैव स्यात्। एवं विधा संधि प्रत्युदाहरणे नास्ति। गृह्यमाणो विशेषो यस्यां प्रत्यासत्तौ सा गृह्यमाण विशेषा संधि। गृह्यमाणो विशेषो यस्यां प्रत्यासत्तौ।
यस्यां प्रत्यासक्तौ विशेषो गृह्यमाणो अस्ति सा गृह्यमाण विशेषः सन्धि। तो एवं विधा संधि प्रत्युदाहरणे नास्ति राज्यो ब्राह्मणैः सह गृह्यमाणः विशेषो बहुव्रीहि समासः अस्ति यस्यां प्रत्यासक्तौ सा संधि। गृह्यमाणः विशेषो यस्यां प्रत्यासक्तौ सा गृह्यमाण विशेषः संधि। अत्र राज्यो ब्राह्मणी से देश प्रत्यासक्तो भी राजा हैं और उधर ब्राह्मण है। राज्ञा ब्राह्मणी से देश प्रत्यासक्ति तो अस्ति। यदि एकस्मिन् देशे राजानोऽपि तिष्ठन्ति ब्राह्मणापि तिष्ठन्ति देश प्रत्यासक्तो भी सत्यां मूर्ति विभाग स्वरूप भेद राज्ञः ब्राह्मणानां च राज्य इति एकवचनमेव अस्ति ब्राह्मण बहुवचनान्त प्रयोगः अस्ति। राज्ञः ब्राह्मणानां च मूर्ति विभाग स्वरूप भेदो अस्ति। तेषां शरीरस्य यः पृथक् विभागः अस्ति न राजा कश्चित् अन्यः अस्ति ब्राह्मणास्ते पृथक् देश सामीप्यम् अस्ति। राज्ञः ब्राह्मणैः सह प्रत्यासक्ति वर्तते तथापि सत्यामपि तस्यां मूर्ति विभागो मूर्ति विशेषो राज्यो ब्राह्मणानां च क्रियते। मूर्ति विभाग मूर्ति विशेष माने राज्ञः शरीरं भिन्नम् अस्ति ब्राह्मणानां च शरीरं भिन्नम् अस्ति। एवं रूपेण तत्र मूर्ति विभाग स्वरूप भेदो क्रियते इति ब्राह्मण मिश्रो राजा इति प्रत्युदाह्रियते। ब्राह्मणै मिश्रो राजा एवं प्रत्युदाहरणं दीयते। विशेष किं भवति व्यावृत्ति पृथक्करणं गृह्यमाणो व्यावृत्तिर्यस्यां प्रत्यासक्तौ विशेष इति व्यावृत्ति माने भेद गृह्यमाण हो रहा है व्यावृत्ति गृह्यमाण हो रही है जिस प्रत्यासक्ति में समीपता में भेद भी पता चल रहा है। ब्राह्मण अलग है राजा अलग है तर्हि प्रत्यासक्ति देश प्रत्यासक्तिस्तु अस्ति। एकस्मिन् स्थाने राजा अपि तिष्ठति ब्राह्मणापि तिष्ठन्ति परं तत्र किमस्ति विशेषः भेदोऽपि अस्ति। गृह्यमाण स्पष्टं रूपेण गृह्यते गृह्यमाण विशेषो भेदो यस्यां प्रत्यासक्तौ तथा विधा अत्र संधि गृह्यते। तथा विधो संधि संधि शब्द पुल्लिंगो अस्ति हिंदी भाषायां स्त्रीलिंग अस्ति। संधि कर ली उसने उसके साथ संधि कर ली। संस्कृते तो अनेन तेन सह संधि कृतोस्ति न तो कृता अस्ति संधि कृतोस्ति। धी प्रत्यांता शब्द पुल्लिंगे भवन्ति। क्यंतो घु घी क्यंतो घ्यू घी की प्रत्यांता शब्द क्यंतो घु सूत्रमस्ति वर्णोच्चारण शिक्षा नहीं वो लिंगानुशासन सूत्रमस्ति क्यंतो घु घु संज्ञका धातवः की प्रत्यांतः पुल्लिंगे भवन्ति। घुसंज्ञा धा धातु अस्ति घुसंज्ञा की प्रत्यांतः अस्ति उपसर्गे घो की पुल्लिंगे भवन्ति। उदाहरणेषु अविभागापत्तिरेव गुडमिश्रा गुडमिश्रा इत्यत्र उदाहरणेषु तु तथा मूर्ति विभागो नास्ति। गुडै मिश्रा गुडमिश्रा इति तत्र विभाग पृथक् स न प्रतीयते। यदि यथा प्रत्युदाहरणे प्रतीयते परस्पर मूर्ति विभाग स्वरूप भेद यथा प्रतीयते तथा उदाहरणे न प्रतीयते। नयो गुण प्रतिषेधे संपाद्य हितालमर्थास्तद्धिता
संपादी अर्ह हित अलम इत्येवम् अर्थः ये तद्धिता तदन्तानि उत्तरपदानि नयो गुण प्रतिषेधे वर्तमानात् पराणि अन्तोदात्तानि भवन्ति। संपादी अर्ह हित अलम इत्येवम् अर्थः ये तद्धिता तदन्तानि उत्तरपदानि नयो गुण प्रतिषेधे वर्तमानात् पराणि अन्तोदात्तानि भवन्ति। संपादी यथा कर्णवेष्टकाभ्याम संपादी मुखम कारणवेष्टिककम कित अन्तोदात्तं भवति। ठक् प्रत्ययो अस्ति इति कृत्वा कित अन्तोदात्तं कित अन्तोदात्तं है और ठक् आराध गोकुल सिंह का वर्णन ठक् तत् ठे अधिकारे ठग अस्ति। नया परेशान संपादी अर इत्येवम् अर्थः ये तदिता तदन्तानि उत्तरपादी नयो गुण प्रतिषेधे वर्तमानात् पराणि अन्तोदात्तानि भवन्ति। नए शब्दो अस्ति न निषेधवाचक तस्मात् पराणि अर्ह अर्थे हित अर्थे अलम अर्थे संपादिनी अर्थे कर्णवेष्टकाभ्याम संपादी मुखम कारणवेष्टिकम न कारणवेष्टिकम अकारणवेष्टिकम केवलम कारणवेष्टिकम अन्तोदात्तो अस्ति पुनः न कारणवेष्टिकम अकारणवेष्टिकम सैव अन्तोदात्ता तिष्ठति नो चेत् किं स्यात् तत्पुरुषे तुल्यार्थ क्रिया सप्तम्यमाना अव्यय द्वितीया कृत्या पूर्वपद प्रकृति स्वर स्यात्। यदि एतत् सूत्रं न स्यात् पूर्वपद प्रकृति स्वर स्यात्। तथैव अग्रे छेदमर्ति छैदिक न छैदिको अच्छैदिक अन्तोदात्तं जाति। वत्सेभ्यो हितो वत्सीय न वत्सीयो अवत्सीय। अवत्सीय शब्द से अर्थ एवं नास्ति वत्सीय यह अस्ति तस्मात् भिन्ना अवत्सीय एवं नास्ति। किमस्ति वत्सेभ्यो न हिता वत्सीय वत्सानां कृते या हितकारी नास्ति अधिकं दुग्धं दोग्धि स वत्सीय उच्यते। तेषां कृते अल्पं दुग्धं परित्यजति स वत्सीय अवत्सीय भवति। अलमर्थ संतापाय प्रभवति सांतापिका न सांतापिको अशांति। सर्वत्र गुण प्रतिषेधा तथैव कर्तुं शक्यते यदा अस्मर्थ समासो भवति। न शब्दस्य उत्तरपदेन संबंधो नास्ति क्रियया संबंधो अस्ति तदा गुण प्रतिषेधा वक्तुं शक्यते। नयो गुण प्रतिषेधे गुण प्रतिषेधे इति तद्धित अर्थे यस्मिन् अर्थे इमे प्रत्यया भवन्ति तद्धितार्थस्य यदा निषेधः क्रियते यथा संतापाय प्रभवति तदा प्रभवति इत्यस्य यदा निषेधः क्रियते संतापाय न प्रभवति तदा अशान्तापिका इति भवति। एवमेव वत्सेभ्यो न हिता तथैव छेदं न अर्हति कर्णवेष्टकाभ्याम न संपादि मुखम अकारणवेष्टिकम कर्णवेष्टकाभ्याम संपादि मुखम संपादि नास्ति न संपादि मुखम। एवं अत्र अस्ति तद्धित प्रत्यय प्रत्ययग्रहण परिभाषा तदन्ति विज्ञायते गुण प्रतिषेध यस्मिन् वाक्यार्थे तद्धिता उत्पद्यते स तद्धितस्य प्रवृत्ति निमित्तं विधीयते। यस्मिन् वाक्यार्थे यथा तस्मै हितम् इति वाक्यार्थे तद्धिता उत्पद्यते स तद्धितस्य प्रवृत्ति निमित्तं ग्रहीष्यामः तं तद्धितस्य प्रवृत्ति निमित्तं ग्रहीष्यामः। यथार्थ गुण प्रतिषेधे गुण प्रतिषेधः किं भवति प्रवृत्ति निमित्तस्य प्रतिषेधः। प्रवृत्ति निमित्तं किम् अस्ति यस्मिन् वाक्यार्थे
तद्धित उत्पद्यते स तद्धितस्य प्रवृत्तिनिमित्तं विधीयते। प्रत्येक ग्रहण परिभाषा तदंत विज्ञायते तद्धिता इति तद्धितान्ता शब्द। केवलं तद्धिता न गृह्यते तद्धितान्ता शब्द। अर्थ गुण प्रतिषेधे यस्मिन् वाक्यार्थे तद्धिता उत्पद्यते यथा तस्मै इदं संपादिनी तदर्हति इमे अर्थः अत्र प्रवृत्ति निमित्त तद्धितस्य प्रवृत्ति निमित्त भूता सन्ति। उपकारी सिद्धम अंगम साध्यो अनुपकारकस्त्वंगी अंगी गुण इति पर्यायो हेतौ। गुणस्य प्रतिषेधो गुण प्रतिषेधः गुण प्रतिषेधे चेत् न वर्तते। गुणस्य चेत् प्रतिषेधे न वर्तते। कर्णवेष्टकम वेष्टकिकम कर्णवेष्टकाभ्याम संपादित सौवते मुखम। वत्सेभ्यो हितो वत्सीय न वत्सीयो अवत्सीय। अलमर्थ संतापाय प्रभवति सांतापिक न सांतापिको असांतापिक न इति किम गर्धव रथम अरति गार्धव रथिक विगार्धव रथिक नैति किम गर्धव रथम अरति स गार्धव रथिको भवति। अत्र नया परम नास्ति। गुणस्य प्रतिषेधो भी न भविष्यति यदा नय नास्ति चेत्। गुणस्तु अस्ति पर गुणस्य प्रतिषेधो नास्ति। तद्धितस्य तद्धित प्रत्ययस्य प्रवृत्ति निमित्तं तु अस्ति अर्हति अर्थः। विगार्धव रथिका अत्र गुण प्रतिषेधः एवं भविष्यति न इत्यनेनापि निषेधः क्रियते वि इत्यनेनापि। विगतः गार्धव रथिका इति विगार्धव रथिका अत्र वि शब्दः अस्ति। वि इति पूर्वप्रकृति स्वरेण उदात्तो भविष्यति। गुण प्रतिषेधः इति किं गार्धव रथिकादन्य अगार्धव रथिका अत्र पूर्वप्रकृति स्वरः भवति। गार्धव रथिकादन्य परिदास प्रतिषेधो अस्ति। गुण इति तद्धितार्थ प्रवृत्ति निमित्तं संपादित्वादि उच्यते। तद्धितार्थ प्रवृत्ति निमित्तं संपादित्वादि उच्यते गुण इत्यनेन। तत्प्रतिषेधो यत्र उच्यते समासे तत्रयं विधि। तत्प्रतिषेधो यत्र उच्यते प्रसज्य प्रतिषेधेन सर्वेण प्रसज्य प्रतिषेधे अयं विधि न पर्युदास। अगार्धव रथिका इत्यत्र प्रत्युदाहरणे अस्य विधेर अभावं दर्शयति। तद्धितार्थ प्रवृत्ति निमित्तं तद्धितार्थ गणवेष्टकाभ्यां संपादित्येवम् आदि तद्धितार्थ अस्ति। तत्र यत् प्रवृत्ति निमित्तं तद्धितान्त शब्दस्य तद्गुण उच्यते। तर्हि अग्रे अस्ति कर्णवेष्टकाभ्यां न संपादि मुखम इति। गुण इति तद्धितार्थ प्रवृत्ति निमित्तं संपादित्वादि उच्यते। तत्प्रतिषेधो यत्र उच्यते समासे तत्रायं विधि। संपादी अर्ह इतालमर्थ इति किं पाणिनीयम् अधीते पाणिनीय
न पाणिनीयो अपाणिनीय अत्र संपादि अरहितम हितम अलम अर्था तद्धिता न सन्ति अत्र तु तद अधीते तद्वेद अर्थे तद्धितो अस्ति तद्धिता इति किं कन्यां वोढुम् अर्हति कन्याया वोढा न वोढा वोढा अर्हे कृतस्य इति त्रिस् वर्तते तद्धित् प्रत्ययो नास्ति कन्यां वोढुम् अर्हति इति कन्याया वोढा कन्याया ओढा लिखितम् अथवा कन्या वोढा लिखितम् कन्या ओढा तस्मिन् पुस्तके कन्याया ओढा इति स्यात् ओढा इति वह धातो कथं रूपं भवति ओढा पुनः जसस्तथोर्धोधा त्रिच् इत्यस्य धत्वं पुनः ष्टुनाष्टु धत्वं पुनः ढौढे लोप पुनः सहि बहुरोधवर्णस्य सह वह धातो वकारस्य वकारस्थकारस्य ओकारादेश ओढा न वोढा अवोढा कन्याया वोढा न वोढा अवोढा इति जातम् तर्हि तद्धितो नास्ति अत्र तु कृत् प्रत्यन्त अस्ति शब्दः कृदन्त अस्ति कृत् प्रत्यन्त येतोश्च तदर्थे यत् इत्येतौ यौ तद्धितौ अतदर्थे वर्तेते तदन्तस्य उत्तरपदस्य नयो गुणप्रतिषेधः विषयाद् अन्त उदात्तो भवति यत् इत्येतौ यौ तद्धितौ अतदर्थे वर्तेते हैं यत् इत्येतौ यौ तद्धितौ अतदर्थे वर्तते तदन्तस्य उत्तरपदस्य नयो गुणप्रतिषेध विषयाद् अन्त उदात्तो भवति यत् इत्येतौ यौ तद्धितौ अतदर्थे वर्तेते तदन्तस्य उत्तरपदस्य नयो गुणप्रतिषेध विषयाद् अन्त उदात्तो भवति तस्मै इदं तदर्थं भवति न तदर्थम् अतदर्थं भवति अवगतं यथा उदाहरणेन ज्ञानं भविष्यति प्रत्युदाहरणेन पाषाणां समूहः पाश्या तदर्थ नास्ति सर्वत्र उदाहरणेषु तदर्थो न भविष्यति प्रत्युदाहरणे तदर्थः प्राप्स्यते यथा पाषाणां समूहः पाश्या न पाश्या अपाश्या अत्रिण्या दन्तेषु हम दन्त्यं न दन्त्यम् अदन्त्यम् अकर्ण्यम् अतदर्थे इति किं पादार्थम् उद्गम पाद्यं न पाद्यम् अपाद्यम् अत्र पादार्थम् उद्गम तस्मै इदं पैर धोने के लिए जल पाद्यम न पाद्यम अपाद्यम अत्र तु अ इत्येतस्य उदात्तो भविष्यति निपातादि उदात्त पूर्वप्रकृतिस्वर अथ पाषाणां समूह पाश्या न पाश्या अपाश्या अत्र तु अन्तोदात्तो भविष्यति सर्वत्र तद्धिता इत्येव अदेयम् अत्र तद्धिता नास्ति यत् प्रत्ययो तदन्तस्य उत्तरपदस्य नयो गुणप्रतिषेध विषयादन्त उदात्तो भवति यत् इत्येतौ तद्धितौ उपरिष्टात् तद्धिते इति अनुवर्तते तद्धिता इति अनुवर्तते अदेयमत्र कृत् प्रत्ययो अस्ति अचो यत् अतः तद्धिता नास्ति इति कृत्वा पूर्वप्रकृतिस्वर गुणप्रतिषेधे इत्येव दन्त्यादन्यत् अदन्त्यम् दन्त्यादन्यत् अदन्त्यम् इति अकारस्य उदात्तत्वम् अस्ति निरनुबन्ध एकानुबन्धकयोर्ययतोर्ग्रहणादि न भवति निरनुबन्धक एकानुबन्धकयोर्ययतोर्ग्रहणादि न भवति वामदेवात् डड्यौ अवगतम् वामदेव्यं न वामदेव्यम् अवामदेव्यम् इति
निरनुबंधक एकानुबंधकयोर ययतोर ग्रहणात् ई न भवति। निरनुबंधक एकानुबंधकयोर ययतोर ग्रहणादि न भवति। यथा निरनुबंधकं भवति एकानुबंधकं भवति। निरनुबंधक एकानुबंधकयोर ययतोर ग्रहणात् इह न भवति। वाम देवात् यद्यौ वाम देव्यम न वाम देव्यम अवाम देव्यम। निरनुबंधक एकानुबंधकयोर ययतोर ग्रहणात् एवं कथयन्ति। वामदेवा दद्यौ इति वामदेव्यं न वामदेव्यम् अवामदेव्यम् इत्यत्र अ इत्यस्य प्रकृतिस्वरो अस्ति। निरनुबंधक ग्रहणे न सानुबंधकस्य ग्रहणं भवति। ये ग्रहणे द्यत् किमस्ति सूत्रं वामदेवा दद्यौ द्य इत्यस्य ग्रहणं न भविष्यति। निरनुबंध ग्रहणे सानुबंधकस्य ग्रहणं न भविष्यति। तथैव एकानुबंध ग्रहणे न द्वयोनुबंधकस्य ग्रहणं भविष्यति। यथा यत् ग्रहणे द्यत् इत्यस्य ग्रहणं न भविष्यति। य ग्रहणे द्य इत्यस्य ग्रहणं न भविष्यति। अथ यत् ग्रहणे द्यत् इत्यस्य ग्रहणं न भविष्यति। वामदेवा दद्यौ वामदेव शब्दात् द्य प्रत्ययो भवति द्यत् प्रत्ययो भवति। तत्र अयं स्वरः न लगिष्यति यतोश्च तदर्थे। अवाम देव्यमिति रूपं स्वर विषये साधयामः तदा वामदेवा दद्यौ इति डे प्रत्यय डत् प्रत्यय वामदेव्यं न वामदेव्यम् अवामदेव्यं प्रकृतिस्वरौ न भवति। पूर्वपद प्रकृतिस्वर एव भवति। कथम् एतत् ज्ञायते? निरनुबंध ग्रहणे न सानुबंधकस्य एकानुबंध ग्रहणे न द्वयोनुबंधकस्य कथम् एतत् ज्ञायते? यतोश्च तदर्थे इति सूत्रेण वामदेवा दद्यौ सूत्रमस्ति न। तत्र एका कारिका अस्ति चतुर्थे अध्याये उद्घाटयन्तु। वामदेवा दद्यौ द्वितीय पादे सिद्धे यस्येति लोपेन किमर्थं ययतौ डितौ। ये प्रत्यय यत् प्रत्ययश्च कर्ता भयसंज्ञा भविष्यति भयसंज्ञायां यस्येति च लोपो भविष्यति अकारस्य लोपः इष्यते अलम्। पुनः किमर्थं डितौ ययतौ डितौ करोति आचार्य। यस्येति लोपेनैव कार्यं सेत्स्यति। डे प्रत्ययं डित् द्य प्रत्ययं द्यत् प्रत्ययं डित् किमर्थं करोति? ययतौ इति वामदेवात् ययतो इति एतावन्मात्रं वक्तव्यम्। तर्हि अस्य उत्तरं दीयते ग्रहणं मा अतदर्थे भूत्। वामदेवा दद्यौ किमस्ति एतत् सूत्रं ययतोश्च तदर्थे ग्रहणं मा भूत्। मा शब्दः भूत् इत्यनेन सम्बध्यते। अतदर्थे यतोश्च तदर्थे इत्यत्र अनयोर्ग्रहणं मा भूत् वामदेव्यस्य न स्वरे। यदा न वामदेव्यम् अवामदेव्यम् इति यदा साध्यते रूप सिद्धि क्रियते स्वर विषयकम् अत्र स्वर विषयकः प्रयोगः यदा साध्यते तत्र अवामदेव्यम् इत्यत्र ययतो अनयो अनेन सूत्रेण विहितयो ययतो ग्रहणम् अभूत्।
अनेन सूत्रेण विहितयो यतो ग्रहणं माभूत् एतदर्थं डित् करोति। उत्तरपद संतोदातत्वे विधीयमाने अनयोर्ग्रहणम् आभूत्। अनन्वन्द ग्रहण परिभाषया एकान्वन्द ग्रहण परिभाषया च अनयोर् निवृत्ति क्रियते हैं। तरी अच का आवश्यकता अच क इत्येवम् अशक्तौ गम्यमानायाम् उत्तरपदं नयः परम् अन्तोदात्तं भवति। अच क इत्येवम् अन्तम् अशक्तो गम्यमानायाम् उत्तरपदं नयः परम् अन्तोदात्तं भवति। अपचो यः पठितुं वक्तुं न शक्नोति। अजयः क खल्वपि अविक्षिपः अविलिखः। अपचो यः पक्तुं न शक्नोति। अजयः यः जेतुं न शक्नोति। कः खल्वपि अविक्षिपः अविलिखः। असक्तो इति किम्? अपचा दीक्षित अपचा परिव्राजकः। अपचोऽयं किमस्ति अत्र? अपचा दीक्षित अपच परिव्राजकः। दीक्षिता यः भवति न स पाकं न करोति। अपच दीक्षां गृह्णाति यदा यज्ञ दीक्षां गृह्णाति तस्मिन् काले स पाकं न करोति एवमेव दुग्धपानादिकं करोति। तदा धारोष्णं दुग्धं निस्सार्य पिबति अथवा किमपि फलादिकमेव भक्षयति। पाकं न करोति अपक्वमेव भक्षयति। तर्हि अपच परिव्राजकात् परिव्राजको न पाकं करोति। अच कावशक्तौ अच क इत्येवमन्तम् अशक्तौ गम्यमानायाम् उत्तरपदं नयः परम् अन्तोदात्तं भवति। अपचो यः पक्तुं न शक्नोति जेतुं न शक्नोति। एवम् अस्ति। आक्रोशे च गम्यमाने नय उत्तरम् अचकावन्तम् अचकान्तम् अन्तोदात्तं भवति। अपचोऽयं जाल्मा अपठोऽयं जाल्मा पक्तुं पठितुं शक्तोऽपि एवम् आकृष्यते। पक्तुं पठितुं शक्तोऽपि एवम् आकृष्यते। अविक्षिप अविलिख। वक्तुं पठितुं शक्तोऽपि एवम् आकृष्यते अविक्षिपः अविलिखः। तर्हि आक्रोशे गम्यमाने नया उत्तरम् अचकान्तमन्तोदात्तं भवति। अपचोऽयं जाल्मा अपठोऽयं जाल्मा वक्तुं पठितुं शक्तोऽपि एवम् आकृष्यते। संज्ञायाम् अपचोऽयं जाल्मा लोभोऽत्र विवक्षितः न तु अशक्ति। अपचोऽयं जाल्मा लोभो विवक्षितः पकाता नहीं बस जाल में अशक्ति नास्ति। तथैव अपठोऽयं जाल्मा या कश्चित् पठितुं शक्तोऽपि एवम् आकृष्यते। पढ़ता नहीं है ये दुष्ट पढ़ता नहीं है, हैं? तो अपठोऽयं जाल्मा अविक्षिप अविलिख तथैव क प्रत्ययान्तम् अस्ति। विलेखितुं न शक्नोति। आक्रोश ये विलिखितुं शक्तोऽपि एवम् आकृष्यते अविलिख। उपरिष्टात् तु अविलिख तदस्ति असक्ति गम्यमाना अस्ति। अत्र आक्रोशे गम्यमाने अस्ति। लिख नहीं सकता है और ये लिखने की शक्ति रखते हुए भी लिखता नहीं। उपरिष्टात् अशक्तौ गम्यमाना अस्ति। अत्र तु आक्रोश अस्ति। वक्तुः आक्रोश अस्ति। या कश्चित् वक्ता अस्य विषये वदति स वदति
संज्ञायाम आक्रोशे गम्यमाने नया परमुत्तर पदम संज्ञायाम वर्तमानम अंतोदात्तम भवति। अदेव दत्तः, अयज्य दत्तः, अविष्णुमित्रः, अदेव दत्तः, अयज्य दत्तः, अविष्णुमित्रः, अत्र किमस्ति? नया परमुत्तर पदम संज्ञायाम वर्तमानम अंतोदात्तम भवति। आक्रोशे इति अनुवर्तते। नया परमुत्तर पदम संज्ञायाम वर्तमानम अंतोदात्तम भवति। अदेव दत्तः, यो देवदत्ता सन तत् कार्यम न करोति स्वयं आक्रोश्यते हैं। उसके प्रति ऐसे रोष दिखाते हैं कि ये देवदत्त होता हुआ और वैसे कार्य देवों का द्वारा दिया हुआ देवदत्त होता है, और फिर ये ऐसे उल्टे पुल्टे काम कर रहा है, हैं? उसके नाम के अनुरूप नहीं करता ना कोई काम, तो फिर उसको आक्रोश से दिखा रहे हैं, आक्रोश दिखा रहे हैं। कृत्यो के इष्णुचार वादयश्च, कृत्य उक इष्णु चित्तेवमन्ता चार्वादय नया उत्तरे अंतोदत्ता भवन्ति। कृत्य अकर्तव्यम, अकरणीयम, उक अनागामुकम, अनपलासुकम, इष्णु अनलंकरिष्णु, अनिराकरिष्णु। कृत्य उक इष्णु चित्तेवमन्तः चार्वादय नया उत्तरे अंतोदत्ता भवन्ति। कृत्य अकर्तव्यम, अकरणीयम, उक अनागामुकम, अनपलाशुकम, इष्णुच अनलंकरिष्णु, अनिराकरिष्णु। इष्णुच ग्रहणे कर्तृभुवक इष्णुच इत्यस्य द्वन्द्वबन्धकस्यापि ग्रहणम इकारादेर विधान सामर्थ्यात् भवति। अनाढ्यम भविष्णु, अशुभं भविष्णु। इष्णुच ग्रहणे कर्तृभुवक इष्णुच इत्यस्य द्वन्द्वबन्धकस्यापि ग्रहणम, कर्तृभुवक इष्णुच को कहें इत्यस्य द्वन्द्वबन्धकस्यापि ग्रहणम इकारादेर विधान सामर्थ्यात् भवति। इकारादेर विधान सामर्थ्यात् भवति। अनाढ्यम भविष्णु, अशुभं भविष्णु। हैं? कृत उक इष्णुच इत्येवमन्ता चार्वादय नय उत्तरयन्तोदत्ता भवन्ति। इष्णुच ग्रहणे कर्तृभुवक द्वन्द्वबन्धकस्यापि ग्रहणम इकारादेर विधान सामर्थ्यात्। अत्र इकारादि किमर्थं करोति? कृत्य प्रत्यांता, उक प्रत्यांता, इष्णुचिति इष्णु इति एतावन् मात्रं वक्तव्यम्। आर्धातुकस्य डोलादे इटागमो भविष्यति। इष्णुचि इति वक्तव्यम्। अहं तु एतत् कथयामि। कर्तृभुवक खष्णुच इति वक्तव्यम्। इकारादि किमर्थं करोति? आर्धातुकस्य डोलादे इति इडागमो स्वतः एव भविष्यति। खिष्णुच प्रत्ययस्य खित इति कृता तस्य प्रयोजनम् अस्ति। खिति नव्यस्य अरुर्द्विष दजन्तस्य मुम् आगमो भवति। खिष्णुच इत्यस्य एवं स्यात्। तत्र स्नु इति इडागमो भविष्यति न? इष्णुच यदि भवति तदा तु शकारादि कर्तव्यं नास्ति, एवमेव भविष्यति।
आ धातु को षेड बोला दे ईट आगमो भविष्यति ना। खकारस्तु लशक पदते इत संज्ञा भविष्यति। पुनः आर्धातु का षेड वदति ईट आगमो भविष्यति। तदा एतदुच्यते इष्णुच ग्रहणे। अत्र इष्णुच शब्दो अस्ति न, कर्तृवाक्यष्णुच इत्यस्य द्वन्द्वबन्धकस्यापि ग्रहणम्। तत्र द्वन्द्वबन्धकः अस्ति न, अत्र खकारनुबन्धः चकारनुबन्धः। पश्यतु, खकारोऽपि अस्ति चकारोऽपि अस्ति। एकानुबन्धग्रहणेन द्वन्द्वबन्धकस्य ग्रहणं भवति। तर्हि इष्णुच इत्यत्र तु एकानुबन्धकम् अस्ति, एकानुबन्धकः चकारः अस्ति। तर्हि एकानुबन्धग्रहणेन द्वन्द्वबन्धकस्य ग्रहणं भवति। द्वन्द्वबन्धकः अस्ति खिष्णुच। पुनरपि इष्णुच ग्रहणे खिष्णुच ग्रहणं भविष्यति। कथं भविष्यति? इकारादेर्विधान सामर्थ्यात्। तत्र खिष्णुच इति इकारादि तत्र काशिकाम् उद्घाटयतु। खिष्णुच विधायकं सूत्रम् एकदा उद्घाटयतु। तृतीय अध्याये द्वितीय पादे तृतीय अध्याये बालिका भी उद्घाटयन्तु। तृतीय अध्याये द्वितीय पादे सप्तपञ्चाशत्तमं सूत्रम् द्वितीय पादे। तर्हि अत्र अस्ति उदात्तत्वात् भुवा सिद्धम् इकारादित्वं विष्णुता। भूधातो इकारादित्वं तु स्वतः एव भविष्यति आर्धातु का षेड् बलादि इत्यनेन। तर्हि खिष्णुच प्रत्ययस्य विधानं किमर्थं क्रियते? खिष्णुच इति प्रत्ययस्य विधानं स्यात् यथा मया लिखितम् अस्ति न। नहीं, भूधातुरस्ति न, तद्ध्यानं ददातु। कर्तृ भुवा खिष्णुस्तुतयम्। भूधातो विधीयते, अनिट् धातो कथम् आगमिष्यति? कर्तृवाक्यष्णुस्तुतयोः उदात्तत्वात् भुवा सिद्धम् इकारादित्वं विष्णु च नयस्तु स्वर सिद्ध्यर्थम् इकारादित्वम् इष्यते। नयः परस्य कृत्युकेषु चार्वादयस्य इति स्वरं स्वरः स्यात्। एतदर्थम् अत्र इकारादित्वम् उच्यते। तृतीय अध्यायस्य तत् कार्यं नयस्तु स्वर सिद्ध्यर्थम् इकारादित्वम् इष्णुचः। अवगतम्? तर्हि अनाढ्यं भविष्णु, अशुभं अशुभगं भविष्णु इति भविष्यति। चार्वादय अचारु असाधु अयौधिक अवदान्यः। चारु चार्वादय इति गण अस्ति। साधु यौधिक अनंगमेजय। अत्र द्वितीये न समासे अन्तोदात्तत्वम्। अनंगमेजय अनंगमेजय शब्दो अस्ति तो एकः नय समासो अन्यदपि भविष्यति तदा अन्तोदात्तम्। वदान्य अकस्मात् अनकस्मात्। अत्रापि द्वितीये नय समासे अन्तोदात्तत्वम्। अनकस्मात् वर्तमान वर्धमान त्वरमाण ध्रियमाण क्रियमाण रोचम रोचमान शोभमाना संज्ञा वेते वर्तमानादय संज्ञा द्रष्टव्या। विकार सदृशे व्यस्त समस्ते। विकार सदृशे व्यस्तमपि कार्यं प्राप्नोति समस्तमपि। जैसे न विकार अविकार असदृशः एतद् अस्ति व्यस्तम माने एक एक शब्द। अविकार असदृश और अविकार सदृश अत्र समस्तम अस्ति। गृहपति गृहपति का राजान्न राजान्नो छन्दसि। राजान्न राजन्नो छन्दसि। अराजा अनह। राज और अहन शब्द छंद में। अराजा अनह भाषायां न स्वराय भवति। भाषायां तु न स्वराय भवति। ओम शांति शांति शांति।
नमः।